इति नाम पुस्तकेषु चिह्नं प्रदत्तमस्ति, यथा वेदे उदात्त अनुदात्त स्वरित एवं चिह्नम् अस्ति, तथैव बहुभिः अष्टाध्यायी सम्पादनकाले तत्र यस्य पदस्य अनुवृत्तिः भवति तदर्थं चिह्नं प्रदत्तमस्ति, कुत्र पर्यन्तं गच्छति इति सर्वं तैः चिह्नरूपेण दर्शितमस्ति, किन्तु तदर्थं सूत्रं कृतमस्ति। एकं सूत्रमस्ति स्वरिते नाधिकारः, यस्य पदस्य उपरि स्वरितचिह्नं भवति तदेव पदम् अनुवर्तते, किन्तु आधुनिकपुस्तकेषु चिह्नं नास्ति, अत्र चिह्नं नास्ति, तद् परम्परया गेयमस्ति, टीकादौ लिखितमस्ति, बहुभिः सम्पादनकर्तृभिः चिह्नमपि प्रदत्तमस्ति, यथा गोपालदत्तपाण्डेयः अस्ति, अष्टाध्यायी सम्पादनं कृतमस्ति, तैः चिह्नं कृतमस्ति तत्र, नाम बोल्ड् यस्य पदस्य अनुवृत्तिः भवति अस्मिन् पुस्तके स्यात् न वा अस्मिन् पुस्तके, न अत्र अष्टाध्यायी अस्ति काचित्। गोपालदत्तपाण्डेयः चौखम्बप्रकाशनमस्ति, गोपालदत्तपाण्डेयः कश्चित् सम्पादकः अस्ति, तैः पुस्तके चिह्नं कृतमस्ति, यस्य तत् महाराजाय प्रयच्छन्तु। अत्र यस्य पदस्य अनुवृत्तिः भवति तत्र बोल्ड् कृतमस्ति एतैः। पुनः दीक्षित पुष्पामहोदयायाः यत् पुस्तकमस्ति तत्र तैः किञ्चित् वेदान्तसूत्रवत् चिन्तितमस्ति, अधुना यथा तत्र वेदान्तसूत्रेषु प्रकरणमस्ति अथवा इदमधिकरणमस्ति इदमधिकरणमस्ति तथा तैः चिन्तितमस्ति। इकोयणचि इति सूत्रं पश्यन्तु, तत्र अचि बोल्ड् कृतमस्ति, पुनः कुत्र पर्यन्तं गच्छति बोल्ड् अस्ति, परम्परया ज्ञातुं शक्यमासीत् एतैः किञ्चित् तदेव चिन्तितमस्ति। यत् इदमेव सूत्रमस्ति स्वरिते नाधिकारः, यस्य उपरि तैः स्वरितचिह्नं कृतमस्ति तस्य अनुवृत्तिः गच्छति, किन्तु अधुना स्वरितचिह्नं न नास्ति, उच्चारणे तथा अस्माभिः ज्ञातुं न शक्यते, तस्मात् वेदे चिह्नं प्रदत्तं भवति स्वरितचिह्नम् एवं, एतैः तदा कृत्वा बोल्ड् कृतमस्ति, तस्मात् अचि इति पदम् आगच्छति, अतः अस्मिन् सूत्रे त्रीणि पदानि भवन्ति, एचः इति षष्ठ्यन्तं पदमस्ति, षष्ठ्यन्तं पदं यदा तिष्ठति तदा स्थाने इति पदम् आगच्छति, एचः स्थाने, सप्तम्यन्तं पदं भवति चेत् परे इति पदस्य अस्माभिः प्रयोगः क्रियते, तदा अस्य सूत्रस्य अर्थः भविष्यति अचि परे एचः स्थाने अयवायावः भवन्ति अथवा स्युः, इदं बहुवचनम् अस्ति तस्मात् एकवचनं भवति चेत् स्यात् इति उच्यते, अत्र बहुवचनम् अस्ति अतः अय औ आय आव् चत्वारः सन्ति, तस्मात् अचि परे एचः स्थाने अयवायावः स्युः इति सूत्रार्थः। अचि परे एचः स्थाने
इति सूत्रार्थः। अचि परे एचः स्थाने ऐ औ आय आव च स्युः। अचि परे इत्यस्य स्थाने भिन्न शब्दस्यापि प्रयोगः कर्तुं शक्यते। अचः अव्यवहित पूर्वस्य कः अर्थः? अचः अव्यवहित पूर्वस्य एचः स्थाने आव च स्युः इति सूत्रार्थः। एवम् अर्थः भवति। उदाहरणमस्ति हरये विष्णवे नायकः पुनः पावकः। हरे ए विष्णु ए नई अकः पौ अकः। हरये इत्यस्य संधि विच्छेदः अस्ति। हरे ए विष्णवे इत्यस्य संधि विच्छेदः अस्ति। विष्णु ए नायकः इत्यस्य संधि विच्छेदः। नई अकः पावकः इत्यस्य संधि विच्छेदः। पौ अकः आम् प्रसिद्धा सन्धिः अस्ति। अयादिसन्धिः प्रसिद्धा सन्धिः अस्ति। अधुना अस्माकं सूत्रं वदति अचः अव्यवहित पूर्वस्य एचः स्थाने अय औ आय आव च स्युः। अच् प्रत्याहारे कति वर्णाः आगच्छन्ति? नववर्णाः आगच्छन्ति। एच् प्रत्याहारे चत्वारः वर्णाः आगच्छन्ति। ए ओ ऐ औ। अत्र पश्यन्तु अयम् एकारः अच् अस्ति न वा? अचः पूर्वः एच् अस्ति न वा? अत्रापि अचः पूर्वः एच् अस्ति, अत्रापि अचः पूर्वः एच् अस्ति, अत्रापि अचः पूर्वः एच् अस्ति। तो अचः पूर्वस्य एचः स्थाने किं भवति? अय भवति, अव भवति, आय भवति, आव च भवति। तर्हि अत्र इदं सूत्रं प्राप्तमस्ति, किन्तु समस्या अस्ति अत्र किं भवेत्, एकारस्य स्थाने किं भविष्यति। सूत्रे पूर्वस्य नास्ति, किन्तु अचि परे इति उच्यते। अचि परे भविष्यति चेत् पूर्वस्यैव भविष्यति, अतः तत् फलितार्थकथनम्। हा, तस्मात् फलितार्थकथनम् अस्ति। अचि परे एचः स्थाने यण् सप्तम्यन्तं पदम् अस्ति। सप्तम्यन्तं भवति चेत् परे इति पूर्वस्य इति सूत्रम् आगच्छति, तस्मात् पूर्वस्य कार्यं भवति। अतः अत्र ए ओ ऐ औ, अत्र एकारस्य स्थाने अनेन सूत्रेण कार्यं भविष्यति, अत्र ओकारस्य स्थाने अनेन सूत्रेण कार्यं भविष्यति, अत्र ऐकारस्य स्थाने कार्यं भविष्यति, अत्र औकारस्य स्थाने कार्यं भविष्यति। अनेन सूत्रेण किं क्रियते? एचः स्थाने अय औ आय आव, एते आदेशाः अनेन सूत्रेण भवन्ति। अधुना प्रश्नः अस्ति एकारस्य स्थाने किं भविष्यति? अय अथवा औ अथवा आय अथवा आव, एषा समस्या अस्ति।
तर्हि एको एणचि इति सूत्रे इयं समस्या आगता, एकारस्य स्थाने कः आदेशः भविष्यति, ओकारस्य स्थाने कः आदेशः भविष्यति, ऐकारस्य स्थाने कः भविष्यति, औकारस्य च स्थाने कः भविष्यति इत्येषा समस्या विद्यते। तदा अस्याः समस्यायाः समाधानाय सूत्रमागतं यथा संख्य मनुदेशः समानाम्। किं सूत्रमस्ति? यथा संख्य मनुदेशः समानाम् इति सूत्रमस्ति। यथा संख्य मनुदेशः समानः, इदं परिभाषा सूत्रमस्ति। अस्मिन् सूत्रे त्रीणि पदानि सन्ति, यथा संख्यम् इति अव्ययपदम्, अनुदेशः इति प्रथमान्तं पदम्, समानाम् इति षष्ठ्यन्तं पदम्। यथा संख्यम्, इदम् अव्ययपदम् अस्ति, यथा विधि, यथा शास्त्रम् इति यथा अस्माभिः प्रयोगः क्रियते, अव्ययीभावसमासः अस्ति, अतः अव्ययीभावसमासः यत्र भवति तत्पदम् अव्ययं भवति, अतः यथा संख्यम् इति पदम् अव्ययमस्ति। अनुदेशः इति प्रथमान्तं पदमस्ति, समानाम् इति षष्ठ्यन्तं पदमस्ति। समानाम् इत्यस्य अर्थः अस्ति तुल्यानां, समानसङ्ख्यानाम् एवं वक्तुं शक्यते। एचो यवा यावः इति सूत्रविषये यदि वयं चिन्तयामः, तर्हि एचः कति सन्ति? चत्वारः सन्ति, ए, ओ, ऐ, औ। आदेशः कति सन्ति? चत्वारः सन्ति, अय, औ, आय, आ। तस्मात् आदेशानां स्थानीनां च संख्या समाना अस्ति, तुल्याः सन्ति। चत्वारः आदेशाः सन्ति, चत्वारः स्थानीनः सन्ति। यत् षष्ठ्यन्तं भवति तद् स्थानी भवति, यत् षष्ठ्यन्तं भवति तद् स्थानी भवति, यत् प्रथमान्तं भवति सः आदेशः भवति। एचः इति षष्ठ्यन्तम् अस्ति, तस्मात् स्थानी कः अस्ति? एच्। ते च चत्वारः सन्ति। पुनः अय, औ, आय, आव, एते आदेशाः सन्ति, ते अपि चत्वारः सन्ति। तस्मात् आदेशाः अपि च स्थानिनः तुल्याः सन्ति, समानाः सन्ति। तर्हि इदं सूत्रं वदति समानां नाम तुल्यानां। अनुदेशः इत्यस्य अर्थः भवति सम्बन्धः, अनुदेशः इत्यस्य कः अर्थः? सम्बन्धः। यथा संख्यम् इत्यस्य अर्थः भवति यथाक्रमम्। तर्हि सूत्रार्थः आगच्छति तुल्यानां सम्बन्धः
यथाक्रमं भवति। तुल्यानां संबंधः यथाक्रमं भवति। तर्हि पश्यन्तु, एच् प्रत्याहारे वर्णाः आगच्छन्ति, तेषां क्रमः कः अस्ति? ए, ओ, ऐ, औ, एवं क्रमेण सन्ति। पूर्वं ए, तदनन्तरं ओ, तदनन्तरं ऐ, तदनन्तरम् औ। अत्र आदेशेषु कः क्रमः अस्ति? अयवायावः, अय, अव, आय, आव, अय, अव, आय, पुनः आव। तर्हि यथाक्रमं सम्बन्धः भविष्यति। प्रथमस्य सम्बन्धः प्रथमेन साकं, द्वितीयस्य सम्बन्धः द्वितीयेन साकं, तृतीयस्य तृतीयेन, चतुर्थस्य चतुर्थेन साकं सम्बन्धः भविष्यति। तस्मात् एकारस्य सम्बन्धः केन साकं भविष्यति? अय इत्यनेन साकम्। ओकारस्य अव इत्यनेन साकम्। ऐकारस्य आय इत्यनेन साकम्। औकारस्य आव इत्यनेन साकम्। अतः एकारस्य स्थाने सर्वदा अय भविष्यति, ओकारस्य स्थाने अव भविष्यति, ऐकारस्य स्थाने आय भविष्यति, पुनः औकारस्य स्थाने आव भविष्यति। तुल्यानां सम्बन्धः यथाक्रमं भवति। तर्हि अत्र एकारस्य स्थाने किं भविष्यति? अय भविष्यति। अय भविष्यति तर्हि हर, अय, ए। अत्र ओकारस्य स्थाने अव, विष्ण, अव, ए। ऐकारस्य स्थाने औकारस्य स्थाने पुनः सम्मेलने सति हरये, विष्णवे, नायकः, पावक। एवं प्रकारेण चतुर्णां शब्दानां सिद्धिः भवति।
अयादि संधि विधायकानि अन्यानि सूत्राणि अपि सन्ति, किंतु इदमेव प्रमुखं सूत्रमस्ति। प्रायः तत्र तत्र प्रयोगकाले अस्यैव उदाहरणानि भवन्ति। तर्हि एचो यवायावः इति सूत्रस्य कः अर्थः? अचि परे एचः स्थाने अयवायावः स्युः, अथवा अचः अव्यवहितपूर्वस्य एचः स्थाने अयवायावः स्युः। अत्रैव सूत्रे प्रयोगसिद्धिकाले यथासङ्ख्यमनुदेशः समानाम् इति सूत्रस्य सहयोगः अपेक्षितः। यदि तं विनैव वयं कार्यं कर्तुम् इच्छामः तर्हि सूत्रे सूत्रार्थे एव यथाक्रमम् इति वक्तव्यम्। अचः अव्यवहितपूर्वस्य एचः स्थाने यथाक्रमम् अयवायावः भवन्ति। हा, क्रमात् इति लिखितमस्ति। क्रमात् इति उच्यते चेत् यथासङ्ख्यमनुदेशः समानाम् इति इत्यस्य वर्णनस्य आवश्यकता नास्ति, अतः तद्वक्तव्यमस्ति चेत् अर्थकाले क्रमात् इति न वक्तव्यम्। क्रमात् इति वदामः चेत् तस्य आवश्यकता नास्ति। अतः उभयथा अपि सूत्रार्थः वक्तुं शक्यते। अचः अव्यवहितपूर्वस्य एचः स्थाने यथाक्रमम् अयवायावः भवन्ति। हरये विष्णवे नायकः पावकः, इकारान्तशब्दाः भवन्ति, तेषां चतुर्थेकवचनम् अस्य सूत्रस्य उदाहरणं भवति। उकारान्तशब्दः हरये, रवये, गुरवे, संभवे, सर्वत्रैव अनेन सूत्रेण सन्धिः अस्ति। अन्यानि अपि उदाहरणानि सन्ति, प्रसिद्धं सूत्रमस्ति। वान्तोयि प्रत्यये अपरं सूत्रमस्ति, एतत् सम्बन्धी एव अस्ति। वान्तोयि प्रत्यये वान्तोयि प्रत्यये इति सूत्रमस्ति। अत्र अत्रापि त्रीणि पदानि सन्ति। वान्तः इति प्रथमान्तं पदम्, इ इति सप्तम्यन्तं पदम्, पुनः प्रत्यये इति सप्तम्यन्तं पदम्। वान्तः इति प्रथमान्तं पदम्, इ इति सप्तम्यन्तं पदं, प्रत्यये इति सप्तम्यन्तं पदम्। सूत्रव्याख्यानकाले एका तदन्तविधिः प्रसिद्धा अस्ति, एका तदादिविधिः प्रसिद्धा अस्ति। अचः इति लिखितमस्ति चेत् अजन्तस्य अङ्गस्य, हलः इति अस्ति चेत् हलन्तस्य अङ्गस्य। यदा एकं पदं विशेषणं भवति अपरं विशेष्यं भवति, किमपि पदं विशेषणं भवति किमपि पदं विशेष्यं भवति। भवद्भिः पठितं स्यात् रामशब्दस्य
तृतीया बहुवचनम भवति रामैः। तत्र एकं सूत्रमस्ति अतो भिष ऐस, तत्र अतः इति षष्ठ्यन्तं पदमस्ति, षष्ठ्यन्तं न पञ्चम्यन्तं पदमस्ति, अतः इति पञ्चम्यन्तं पदमस्ति। पुनः अङ्गस्य इति अधिकारः तत्र गच्छति, अङ्गस्य इति षष्ठ्यन्तं पदमस्ति, किन्तु पञ्चमी विभक्तौ तस्य विपरिणामः क्रियते, तर्हि अङ्गात् इति भवति। अतः इति पञ्चम्यन्तम् अस्ति, अङ्गात् इदमपि पञ्चम्यन्तं जातं। विशेषविशेषणपदयोः समाना विभक्ति भवति, अतः अतः इति विशेषणमस्ति, अङ्गात् इति विशेष्यमस्ति। विशेषणं यद्भवति तत्रैव तदन्तविधिः भवति, अतः अतः इति विशेषणमस्ति, अतः अत्र तदन्तविधिः भवति, तेन अतः इत्यस्य अर्थः भवति अदन्तात्, अन्तशब्दस्य योजनं कुर्मः। अतः इति सूत्रे लिखितमस्ति अतः, किन्तु अर्थे किमुच्यते, अदन्तात् अङ्गात् परस्य भिषः ऐस्यात्, अतः इत्यस्य अदन्तात् अयम् अर्थः तदन्तविधिना भवति। तथैव रामशब्दस्य चतुर्थेकवचनं भवति रामाय, तत्र एकं सूत्रमस्ति सुपि च, तत्रापि अतः इति अनुवर्तते, पुनः अङ्गस्य इति गच्छति, तत्र अङ्गस्य इति षष्ठ्यन्तमेव तिष्ठति, पुनः अतः इति अनुवर्तते, तदपि षष्ठ्यन्तम् इति अङ्गीक्रियते। तेन अङ्गस्य इत्यस्य विशेषणमस्ति अतः, अतः तदन्तविधिः भवति, तेन अर्थः भवति अदन्तस्य अङ्गस्य दीर्घा स्यात् सुपि परे, अदन्तस्य अङ्गस्य दीर्घा स्यात् सुपि परे। एवं सर्वत्रैव सूत्रेषु यद् विशेषणं भवति तत्र अन्तपदस्य योजनं कृत्वा अर्थः अस्माभिः क्रियते, यत्र विशेषणं नास्ति तत्र तथा न क्रियते। यथा एको यणचि इत्यत्र एकः इदं कस्यापि विशेषणं नास्ति, अचि इति कस्यापि विशेषणं नास्ति, यण इति कस्यापि विशेषणं नास्ति, किन्तु यदि एकं पदम् अपरस्य विशेषणमस्ति तदा तदन्तविधिः क्रियते। तथैव एका तदादिविधिः अस्ति, यथा अस्मिन्नेव सूत्रे लिखितमस्ति यादौ प्रत्यये परे, वृत्तौ किं लिखितमस्ति, ओदौतोः अव आव एतौ स्तः, सम्पूर्णं न लिखितं, यादौ प्रत्यये परे इति न लिखितम्, अथवा लिखितमस्ति यकारादौ प्रत्यये परे, किं लिखितमस्ति, यकारादौ प्रत्यये परे ओदौतोः अव आव एतौ स्तः यकारादौ प्रत्यये परे। तर्हि यकारादौ प्रत्यये अयमर्थः कुतः आगतः, तर्हि प्रत्यये इति सप्तम्यन्तम् अस्ति, अतः प्रत्यये परे अयमर्थः तु सुस्पष्टः अस्ति। इदमपि सप्तम्यन्तं पदमस्ति, या शब्दस्य या इति हलन्तवर्णः अस्ति तस्य सप्तम्येकवचनमस्ति ई, तर्हि ई इत्यस्य अर्थः कः, यकारे, यकारे इत्यर्थः, यवर्णे एवमपि वक्तुं शक्यते, वर्णस्य निर्देशः क्रियते चेत् कार इति शब्दस्य प्रयोगः क्रियते, तस्मात् ई इत्यस्य कः अर्थः, यकारे। अधुना पश्यन्तु यकारे इदमपि सप्तम्यन्तं पदमस्ति, प्रत्यये इदमपि सप्तम्यन्तं पदमस्ति, समानविभक्ति कदा भवति, यदा विशेषविशेषणभावः भवति, तस्मात् प्रत्यये इत्यस्य विशेषणमस्ति यकारे, तर्हि यकारे इदं विशेषणवाचकं पदमस्ति,
प्रत्यये इति विशेष्यवाचकं पदम् अस्ति। तत्र यदा विशेषणवाचकं पदं सप्तम्यन्तं भवेत्, विशेषणवाचकं पदं सप्तम्यन्तं भवेत्, पुनः सप्तमी वर्णवाचकात् भवेत्। सप्तमी विभक्ति कस्मात् भवेत्? वर्णवाचकात्। यथा या शब्दात् सप्तमी अस्ति, या शब्दात् कस्य वाचकः अस्ति? या वर्णस्यैव वाचकः अस्ति। अतः अत्र वर्णवाचकात् सप्तमी विभक्ति अस्ति वर्णबोधकः। यथा वयं वदामः ग्रामे, तो ग्रामे इत्यत्र सप्तमी तु अस्ति, किन्तु ग्रामशब्दः वर्णवाचकः नास्ति। पदे, पदे इति उच्यते चेत् पदशब्दः अपि वर्णवाचकः नास्ति, किन्तु या इति शब्दः एकस्य वर्णस्य बोधकः अस्ति। तर्हि वर्णवाचकात् यदि सप्तमी अस्ति, पुनः तद् यदि कस्यचित् विशेषणमस्ति, तदा तदादिविधिः भवति। तदादिविधिः भवति इत्यस्य अर्थः अत्र आदिपदस्य प्रयोगः कर्तव्यः, पुनः सप्तमी विभक्तौ प्रयोगः कर्तव्यः। सूत्रं नास्ति, परिभाषा अस्ति। तर्हि यकारशब्दात् आदिशब्दस्य प्रयोगं कुर्मः तर्हि किं भविष्यति? यकारादि। सप्तमी विभक्तौ किं रूपं भविष्यति? यकारादौ। यकारे इत्यस्य तदादिविधिना कः अर्थः भवति? यकारादौ। एवं चिन्तयन्तु, कस्मिंश्चित् सूत्रे अस्ति हलि प्रत्यय, तर्हि यदि तदादिविधिं कुर्मः तर्हि कः अर्थः भविष्यति? हलादौ प्रत्यये। कुत्रचित् लिखितमस्ति बलि प्रत्यये, एवमेव यञ् यञ् प्रत्यये, तर्हि कः अर्थः भविष्यति? ययादौ प्रत्यये। अचि प्रत्यये तर्हि अजादौ प्रत्यये। एवं तदादिविधि कश्चित् काचिदस्ति, तर्हि अत्र तदादिविधि भवति, अतः ई प्रत्यये इत्यस्य अर्थः आगच्छति यकारादौ प्रत्यये अथवा यादौ प्रत्यये, एवमपि वक्तुं शक्यते। ई प्रत्यये इत्यस्य कः अर्थः? यकारादौ प्रत्यये, यादव प्रत्यय। अधुना अस्माकं सूत्रार्थः भवति यकारादौ प्रत्यये परे वान्तः आदेशः भवति। यकारादौ प्रत्यये परे वान्तः आदेशः भवति। यकारादौ प्रत्यये परे वान्तः आदेशः भवति। अधुना प्रश्नः अस्ति वान्तः नाम किम्। तो यस्य अन्ते बकारः भवति सः वान्तः। यथा अस्माभिः पूर्वसूत्रं पठितमस्ति अय औ आय आव। अत्र अय अयम् आदेशः यान्तः अस्ति, आय अयमपि आदेशः यान्तः अस्ति, किन्तु अव
आव एतौ द्वौ बान्तौ स्तः, अतः बान्तः इत्यस्य कः अर्थः भविष्यति? आव आव। तर्हि वयं परिष्कारं कुर्मः, यकारादौ प्रत्यये परे आव आव एतौ आदेशौ भवतः, बान्तः इत्यस्य अर्थः आव आव, कारणम् अनयोर्मध्ये बकारः अस्ति। पुनः अस्य सूत्रस्य संख्या का अस्ति? तर्हि एतस्मात् परमेव अस्ति, एचो यवायावः, एतस्मात् परमेव इदं सूत्रमस्ति। तस्मात् बान्तः कः? तर्हि पूर्वसूत्रेण ज्ञातुं शक्यते बान्तः कः अस्ति। अव अयं बान्तः अस्ति, पुनः आव अयमपि बान्तः अस्ति, अतः बान्तः इत्यस्य कः अर्थः? आव आव। तर्हि अधुना कः अर्थः भविष्यति? यकारादौ प्रत्यये परे आव आव आदेशौ भवतः। किन्तु अधुना प्रश्नः अस्ति कस्य स्थाने? एचो यवायावः इति सूत्रे तु प्रोक्तमस्ति एचः स्थाने, एको यणचि अस्मिन् सूत्रे अपि प्रोक्तमस्ति एकः स्थाने, किन्तु अस्मिन् सूत्रे तु उक्तं नास्ति। यकारादौ प्रत्यये परे अव आदेशः भविष्यति, आव आदेशः भविष्यति, किन्तु कस्य स्थाने भविष्यति इति तु नोक्तम्। तदा अस्माभिः चिन्तनीयम् अव कस्य स्थाने भवति? ओकारस्य स्थाने, अतः वयम् ओकारस्य ग्रहणं कुर्मः। आव कस्य स्थाने भवति? औकारस्य स्थाने। अतः कश्चित् न्यायः अस्ति, एकसम्बन्धिज्ञानम् अपरसम्बन्धिनं स्मारयति। कस्यचित् एकस्य सम्बन्धिना स्मरणं भवति, तर्हि तत्सम्बन्धिना अपरस्यापि तत्र ज्ञानं भवति अथवा तस्य बोधः कर्तव्यः। अतः बान्तः इत्यस्य अर्थः अस्ति अव आव, अव इत्यस्य सम्बन्धी अस्ति ओ, आव इत्यस्य सम्बन्धी अस्ति औ, तस्मात् तयोः अपि अस्मिन् सूत्रे ग्रहणं कर्तव्यम्। तेन सूत्रस्य निष्कृष्टः अर्थः आगच्छति, यकारादौ प्रत्यये परे ओकारस्य औकारस्य च स्थाने क्रमेण अव आव इति एतौ आदेशौ भवतः। यकारादौ प्रत्यये परे ओकारस्य स्थाने औकारस्य च स्थाने अव आव एतौ आदेशौ भवतः, ओकारस्य स्थाने अव, औकारस्य स्थाने आव इति आदेशः भविष्यति। तदेव वृत्तौ लिखितमस्ति, ओदौतोः अव आव। वृत्तौ किं लिखितमस्ति? यकारादौ प्रत्यये परे ओदौतोः एतौ आदेशौ स्तः। ज्ञातम्? हाँ उच्चतम। हाँ हलंत शब्द है, अन्यथा कथम भविष्य? गव्यम नाव्यम इदम् उदाहरणमस्ति। गव्यम् इत्यस्य सन्धिविच्छेदः भवति गोयम्, नाभ्यम् इत्यस्य सन्धिविच्छेदः अस्ति नौ यम्। अत्र गोशब्दात् यत् प्रत्ययः भवति
यत् इत्यत्र यकार मात्रम शिष्यते या एवं यत् इत्यत्र तकारस्य संज्ञा लोपः भवति तर्हि गो या तथैव नौ शब्दात् यत् प्रत्यये कृते सति नौ या पुनः मकारः अस्ति सुप् प्रत्ययः तर्हि गोयम् नौ यम् इति अस्ति अत्र या अयं प्रत्ययः अस्ति कश्चित् तद्धित् प्रत्ययः अस्ति विकारे अर्थे भवति गव्यम् इत्यस्य अर्थः अस्ति गोः विकारः नाम दुग्धं दधि गोमयं गोमूत्रम् एते गव्यपदार्थाः सन्ति पञ्चगव्यम् पुनः नौ शब्दः अस्ति नौकावाचकः तस्मात् यत् प्रत्ययः भवति ते नौ या इति स्थितिः भवति अस्माकं सूत्रं किं वदति यकारादौ प्रत्यये परे ओकारस्य स्थाने अव आदेशः भवति औकारस्य स्थाने आव आदेशः भवति अत्र अयं प्रत्ययः अस्ति पुनः अस्य आदिवर्णः कः अस्ति यकारः अस्ति अतः अयं यकारादिः प्रत्ययः अस्ति यकारादिप्रत्ययः परे अस्ति अतः तस्मिन् परे ओकारस्य स्थाने अव आदेशः भविष्यति अत्रापि यकारादिः प्रत्ययः परे अस्ति अतः अत्र औकारस्य स्थाने आव आदेशः भविष्यति तेन गा अव यम ना आव यम गव्यम् इत्यस्य अर्थः अस्ति गोः विकारः नाव्यम् इत्यस्य अर्थः अस्ति नावातार्यम् यथा गङ्गायां नाव्यं जलमस्ति नौकया तरणयोग्यं यज्जलं भवति तद् नाव्यम् इति उच्यते गङ्गायां नाव्यं जलम् अस्ति किन्तु समुद्रे नाव्यं जलं नास्ति तद् अथवा तस्यापि नौकया तरणं सम्भवति चेत् नाव्यम् इति वक्तुं शक्यते तर्हि यस्य जलस्य तरणं नौकया सम्भवति तद् नाव्यम् इति उच्यते तर्हि नाव्यं नाम नौकया तरणयोग्यम् और गव्यं नाम गोः विकारः अत्र एचो यवायावः इति सूत्रेण कार्यं भवितुं नार्हति कारणम् अत्र अच् नास्ति कश्चित् यदि वदति अत्र एचो यवायावः अनेनैव सूत्रेण भवतु तर्हि तेन न भविष्यति कारणं तत् सूत्रं वदति अचि परे एचः स्थाने अय औ आय आव भवन्ति अत्र तु अच् नास्ति अतः पृथक् सूत्रं कृतमस्ति एकोयणचि अतः अस्मिन् सूत्रे अचि नास्ति गव्यं नाव्यं एतस्मात् परमेव इदं सूत्रमस्ति किन्तु अस्मिन् सूत्रे अचि इति नागच्छति कारणं इकोयणचि इति सूत्रमस्ति ततः परम् एचो यवायावः सूत्रमस्ति ततः परं बान्तो ई प्रत्यये इति सूत्रमस्ति अस्मिन् सूत्रे ई इति सप्तम्यन्तं पदमस्ति तेन इदं सूचितम् अधुना पूर्वतः किमपि सप्तम्यन्तं पदम् अत्र नागच्छति एचो यवायावः इति सूत्रे सप्तम्यन्तं पदं नासीत् अतः तदागतं तस्मात्
यत् पदं यत्र नावश्यकं तस्य अननुवृत्ति सूचये सूचनार्थं किमपि तथा पदं ददाति आचार्यः तेन ज्ञातुं शक्यते इदं पदम् अत्र आगच्छति अथवा नागच्छति तस्मात् अस्मिन् सूत्रे तु इ इति सप्तम्यन्तं पदम् अस्ति पुनः प्रत्यये इति सप्तम्यन्तं पदम् अस्ति अतः अचि इति सप्तम्यन्तं पदं नागच्छति यदि आगमिष्यति चेत् परस्परं विरोधः भविष्यति अचि इत्यस्य अर्थः भविष्यति अचि परे इ इत्यस्य अर्थः भविष्यति यकारे परे तर्हि यकारे परे वा कार्यं भविष्यति अचि परे वा कार्यं भविष्यति अयं विवादः अस्ति तस्मात् तत्पदम् अत्र नागच्छति गव्यं नाव्यम् पञ्चगव्यम् इति प्रसिद्धमस्ति पञ्चगव्ये के पदार्थाः वक्तुं शक्यते गोदुग्धं गोदधि गोघृतं गोमूत्रं पुनः गोमयं पूजादौ तस्य प्राश्नम् आवश्यकं भवति अधुना किं सु तत्रैव एकं वार्तिकमस्ति अध्वपरिमाणे च नाम वार्तिककारः यदा किमपि वार्तिकं वदति चेत् वक्तव्यम् अथवा वाच्यम् इति प्रयोगं करोति परमपि कानिचित् वार्तिकानि आगतानि वार्तिककारात् परमपि पुनः भाष्यकारेण अपि कानिचित् वार्तिकानि प्रोक्तानि सन्ति तत्र वक्तव्यम् अथवा वाच्यम् इति नास्ति अतः इदं भाष्यवार्तिकम् इति वक्तुं शक्यते अध्वपरिमाणे च अध्वपरिमाणे च इत्यस्य उपरि काचित् संख्या लिखिता स्यात् तत् टिप्पण्यां तस्य अर्थः लिखितः अस्ति गोशब्दोकारस्य युतिशब्दे परे अव आदेशः भवति अध्वशब्दः अस्ति अध्वन् मार्गवाचकः अस्ति राजन् शब्दवत् रूपाणि भवन्ति अध्वा अध्वानौ अध्वानः मार्गः इत्यर्थः अध्वपरिमाणं नाम मार्गपरिमाणः तर्हि अध्वपरिमाणे नाम मार्गपरिमाणे गम्ये मार्गपरिमाणे गम्ये कुत्र अस्ति कठोपनिषदि परमं पदं तर्हि अध्वंशब्दस्य मार्गार्थे प्रयोगः अस्ति प्रायः अस्यैव अधिकः प्रयोगः अस्ति मार्गस्य तु तथा मन्ये मार्गस्य गीतायां कुत्रापि प्रयोगः न स्यात् मार्गशब्दस्य पथिनशब्दस्य वा प्रयोगः लभ्यते अध्वशब्दस्य वा प्रयोगः लभ्यते मार्गार्थे पथिनशब्दः प्रसिद्धः अस्ति पुनः अध्वशब्दः प्रसिद्धः अस्ति अयन् अयन् तर्हि अध्वपरिमाणे नाम मार्गपरिमाणे गम्ये गोशब्दोकारस्य स्थाने अव आदेशः भवति युति शब्दे परे वार्तिकार्थः अस्ति मार्गपरिमाणे गम्ये
मार्ग परिमाणे गम्मे वो शब्दों कारस्य स्थाने अव आदेशः भवति युति शब्दे पर किम परिमार्गितव्य नाम धातु रूपम अस्ति सत्यम परिमार्ग तथा परम तत् परिमार्गितव्यम यस्मिन् गता न निवर्तन्ते भूय तत्र दे नाम धातु प्रयोग अस्ति मार्ग शब्दस्यापि नाम धातु प्रयोग अस्ति अयम अर्थ अस्ति मार्ग परिमाणे गम्मे गो शब्दोकारस्य स्थाने अव आदेशः भवति युति शब्दे परे गब्युतिः इति शब्दः अस्ति अस्य संधि विच्छेदः अस्ति गो युति गो युतिः अस्याम अवस्थायाम एचो यबायावः इति सूत्रेणापि अत्र अवादेशः न भविष्यति अच्परे नास्ति वान्तोहि प्रत्यये अनेनापि सूत्रेण अत्र कार्यं भवितुं नार्हति कारणं अत्र प्रत्ययः नास्ति युतिः अयं प्रत्ययः नास्ति अत्र यु धातु अस्ति यु मिश्रणा मिश्रणयो यु यु यौति इति रूपं भवति मिश्रणे मिश्रणं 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 यु मिश्रणा मिश्रणयोः मिश्रणम् इत्यर्थः तस्मात् तत्र इक्तिन् प्रत्ययः अस्ति यु धातोः तिन् प्रत्यये कृते सति युतिः इति शब्दः सिद्ध्यति तस्मात् अयं प्रत्ययः नास्ति अतः यकारादिः अस्ति किन्तु अत्र यु इति धातुः अस्ति प्रत्ययः तस्मात् वान्तोयि प्रत्यये अनेनापि सूत्रेण अत्र कार्यं भवितुं नार्हति अतः वार्तिकम् आरब्धम् तर्हि युति शब्दे परे गो शब्दोकारस्य स्थाने अव आदेशः भवति तेन गब्युतिः इति प्रयोगः सिद्ध्यते अस्य अर्थः अस्ति क्रोशद्वयं क्रोशद्वयस्य कृते गब्युतिः इति प्रयोगः शब्दस्य प्रयोगः भवति मार्गपरिमाणवाचकः अस्ति अयं शब्दः यौगिकः इति अस्माभिः अत्र वक्तुं न शक्यते अयं रूढः शब्दः अस्ति अन्यथा तु कथं गोशब्दस्य अर्थः अस्ति गो युतिशब्दस्य अर्थः अस्ति मिश्रणं तर्हि गब्युतिः इत्यस्य अर्थः कथञ्चित् गवां मिश्रणम् इति वक्तुं शक्यते किन्तु क्रोशद्वये अयं शब्दः रूढः अस्ति पुस्तके लिखितं स्यात् टिप्पण्यां लिखितमस्ति क्रोशद्वये संज्ञा अस्ति रूढः शब्दः अस्ति नाम कथञ्चित् तत् साधितमस्ति तत्र मन्ये व्युत्पत्ति प्रदत्ता स्यात् गावः यूयन्ते गवां मिश्रणं यस्मिन् स्थले भवति तद् स्थलं गव्यूतिः नाम तद् गोचरभूमि तत्र गवां सम्मेलनं नाम मिश्रणं भवति सर्वाः गावः तत्र गच्छन्ति पुनः एवं वक्तुं शक्यते काचित् सीमा स्यात् गवां कृते एतावत् स्थानं ग्रामे ग्राम्यैः त्याज्यं नाम समेषां कृते तु स्थानं देयमस्ति तर्हि यथा दायभागः भवति तर्हि ज्येष्ठपुत्रस्य कृते इदं देयम् अस्य कृते इदं देयं तर्हि पशवः सन्ति यदि सर्वत्रैव वयं कृषिकार्यं कुर्मः तर्हि पशवः कुत्र गमिष्यन्ति तर्हि न्यूनातिन्यूनम् एतावद् स्थानं गवां कृते देयम् इति क्रोशद्वयपरिमाणात्मकः यः भागः अस्ति
तद गवाम कृते देयम एवं काचित परंपरा स्यात् तदनुसारम इदम शब्दः अयम शब्दः तस्मिन् अर्थे प्रसिद्धम् इति वक्तुं शक्यम् अस्ति। किन्तु गव्युतिः अयम शब्दः पुरुषद्वयस्य संज्ञा अस्ति, संज्ञा भवति चेत् अयम शब्दः रूढः अस्ति मण्डपादि शब्दवत्। तस्मात् मार्ग परिमाण परिमाणः गम्यः अस्ति, अतः अनेन वार्तिकेन अवादेशः भवति। किमपि सूत्रं तथापि भवति, येन सूत्रेण वार्तिकेन वा एकस्यैव शब्दस्य सिद्धिः भवति। किन्तु शब्दस्तु साधनीया अस्ति, तस्मात् नाम यदि तदर्थं कर्तव्यमस्ति चेत् क्रियते। प्रायः आचार्यस्य अभिमतं भवति एकेन सूत्रेण अनन्तशब्दानां सिद्धिः स्यात्, किन्तु कश्चित् तथा शब्दः अस्ति चेत् तदर्थं विशिष्टमपि वचनम् आगच्छति। नैकानि सूत्राणि तथा सन्ति, येषाम् एकमेव उदाहरणं भवति। एवम् अयादि सन्धि अस्ति, यद्यपि अच्छन्धि प्रकरणम् अस्ति किन्तु विभागः क्रियते चेत् यण सन्धिः अयादि सन्धिः, तर्हि सूत्रद्वयमस्ति एकं वार्तिकम् अस्ति। अधुना भिन्नं सूत्रमस्ति, किमस्ति? अदेङ्गुणः, इदं अधुना गुणसन्धिः अस्ति, द्वितीयं सूत्रम्। प्रथमं सूत्रमस्ति वृद्धिरादैच् अष्टाध्याय्यां, तदनन्तरम् अदेङ्गुणः। अदेङ्गुणः इति सूत्रमस्ति, इदं च संज्ञासूत्रमस्ति। अत्र अत्रापि त्रीणि पदानि सन्ति, अत् एङ् पुनः गुणः। अत् इति प्रथमान्तं पदम्, एङ् इति प्रथमान्तं पदम्, गुणः इति प्रथमान्तं पदम्। एवं त्रीणि पदानि सन्ति। अत् इत्यस्य अर्थः अस्ति ह्रस्वाकारः। अत् इत्यस्य कः अर्थः? ह्रस्वाकारः। कारणं यत्र ह्रस्वाकारात् परं तकारः आगच्छति तदा ह्रस्वस्यैव ग्रहणं भवति। पुनः एङ् इत्यस्य अर्थः अस्ति ए ओ, तर्हि अर्थः भवति अकारः गुणसंज्ञः भवति, एकारः गुणसंज्ञः भवति, औकारश्च गुणसंज्ञः भवति। अकारः एकारः औकारश्च गुणसंज्ञाः स्युः। अकारः एकारः ओकारश्च, इतः परं किञ्चित् दीर्घप्रकरणमस्ति, अतः यदि द्वादशवादनमपि अधुना भवति, अतः जलं पातुम् इच्छन्ति चेत् गच्छन्तु।